गौरवे गौरचंद्राय राधिकाय तदालय कृष्णाय कृष्णभक्ताय तद्भक्ताय नमः। वंदेहाम् श्रीगुरु श्रीयुतपदकमलाम् श्रीगुरुं वैष्णवांश्च श्रीरूपां साग्रजतां सहागना रघुनाथं मितं तं सजीवम् साद्वैतं सावधुत्वं परिजनासहितं कृष्णचैतन्यदेवम् श्रीराधा कृष्णपदां सहगना ललिता श्रीविशाखान्वितं च Let me be the first to introduce to you Sriman Umapati Das and Srimati Jagamohini Devi Dasi, husband and wife. Hare Krishna. Hare Bol.